श्रीहरिनाममाला स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकम्। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम्। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम्। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम्। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम्। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं। श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम्। योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम्। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम्। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिम्। हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं
गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम् नारायणं निराकारं नरवीरं नरोत्तमम् नृसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमम् पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम् दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम् भूधरं भुवनानन्दं भूतेशं भूतनायकम् भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकम् जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम् त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम् नारायणं निराकारं
नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम् दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम् भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम् योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम् त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनम् लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिम् हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम् नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकम्
पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं,
तं वन्दे परमेश्वरम्। राघवं रामचन्द्रं च रावणारिं रमापतिम्। राजीवलोचनं रामं तं वन्दे रघुनन्दनम्। वामनं विश्वरूपं च वासुदेवं च विठ्ठलम्। विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम्। दामोदरं दिव्यसिंहं दयालुं दीननायकम्। दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतम्। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनम्। मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनम्। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियम्। कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम्। भूधरं भुवनानन्दं भूतेशं भूतनायकम्। भावनैकं भुजङ्गेशं तं वन्दे भवनाशनम्। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकम्। जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनम्। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनम्। चराचरं गुरुं देवं तं वन्दे चक्रपाणिनम्। श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदम्। श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम्। योगीश्वरं यज्ञपतिं यशोदानन्ददायकम्। यमुनाजलकल्लोलं तं वन्दे यदुनायकम्। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितम्। सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम्। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनम्। त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम्। आनन्दं च सदानन्दं तं वन्दे चाघनाशनम्। लीलया धृतभूभारं लोकसत्त्वैकवन्दितम्। लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम्। हरिं च हरिणाक्षं च हरिनाथं हरप्रियम्। हलायुधसहायं च तं वन्दे हनुमत्पतिम्। हरिनामकृता माला पवित्रा पापनाशिनी। बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभम्। गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम्। नारायणं निराकारं नरवीरं नरोत्तमम्। नृसिंहं नागनाथं च तं वन्दे नरकान्तकम्। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमम्। पवित्रं परमानन्दं तं वन्दे परमेश्वरम्। राघवं रामचन्द्रं च रावणारिं रमापतिम्।
राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च वासुदेवं च विठ्ठलम् विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम् दामोदरं दिव्यसिंहं दयालुं दीननायकम् दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतम् मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनम् मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनम् केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम् भूधरं भुवनानन्दं भूतेशं भूतनायकम् भावनैकं भुजङ्गेशं तं वन्दे भवनाशनम् जनार्दनं जगन्नाथं जगज्जाड्यविनाशकम् जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनम् चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनम् चराचरं गुरुं देवं तं वन्दे चक्रपाणिनम् श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम् योगीश्वरं यज्ञपतिं यशोदानन्ददायकम् यमुनाजलकल्लोलं तं वन्दे यदुनायकम् शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम् त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनम् त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनम् लीलया धृतभूभारं लोकसत्त्वैकवन्दितम् लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम् हरिं च हरिणाक्षं च हरिनाथं हरप्रियम् हलायुधसहायं च तं वन्दे हनुमत्पतिम् हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमम् पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारिं रमापतिम् राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च
वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम्
दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनासनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं
तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनासनं जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं
मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनम् केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम् भूधरं भुवनानन्दं भूतेशं भूतनायकम् भावनैकं भुजङ्गेशं तं वन्दे भवनासनम् जनार्दनं जगन्नाथं जगज्जाड्यविनाशकम् जमदग्निं परं ज्योतिस् तं वन्दे जलसायिनम् चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनम् चराचरं गुरुं देवं तं वन्दे चक्रपाणिनम् श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदम् श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम् योगीश्वरं यज्ञपतिं यशोदानन्ददायकम् यमुनाजलकल्लोलं तं वन्दे यदुनायकम् शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितम् सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम् त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनम् त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनम् लीलया धृतभूभारं लोकसत्त्वैकवन्दितम् लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम् हरिं च हरिणाक्षं च हरिनाथं हरप्रियम् हलायुधसहायं च तं वन्दे हनुमत्पतिम् हरिनामकृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभम् गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम् नारायणं निराकारं नरवीरं नरोत्तमम् नृसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमम् पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारिं रमापतिम् राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च वासुदेवं च विठ्ठलम् विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम् दामोदरं दिव्यसिंहं दयालुं दीननायकम् दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतम् मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनम् मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनम् केशवं कमलाकान्तं
कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकम् भूधरं भुवनानन्दं भूतेशं भूतनायकम् भावनैकं भुजङ्गेशं तं वन्दे भवनासनम् जनार्दनं जगन्नाथं जगज्जाड्यविनाशकम् जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनम् चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरं गुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीशुरेश्वरम् योगीश्वरं यज्ञपतिं यशोदानन्ददायकम् यमुनाजलकल्लोलं तं वन्दे यदुनायकम् शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभम् त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनम् लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम् हरिं च हरिणाक्षं च हरिनाथं हरप्रियम् हलायुधसहायं च तं वन्दे हनुमत्पतिम् हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः इति श्री महाबली प्रोक्तम हरिनाममाला स्तोत्रम श्री विष्णोर्पणमस्तु। ओम श्री विष्णवे नमः।